प्रियाः मम श्रद्धेयाः छात्राः, अधुना भवतां कृते मया सुस्वागतं विनिवेद्यते। अहं सूर्यमणिरथः राष्ट्रियसंस्कृतसंस्थानस्य परिसरेषु पुरीनगरे विद्यमानः श्री सदाशिवपरिसरः अन्यतमः अस्ति। तस्य श्री सदाशिवपरिसरस्य साहित्यविभागे अहम् आचार्यपदवीमध्ये कार्यं करोमि। तत्र साहित्यविभागस्य अध्यक्षः अपि अहमस्मि। अधुना भवतां पुरस्तात् काव्यप्रकाशस्य पंचम उल्लासस्य पाठम् आलोचयितुम् अहमत्र उपस्थितोऽस्मि। भवन्तः जानन्ति, काव्यप्रकाशे आचार्य ममटः महता परिश्रमेण अलङ्कारतत्त्वानां सन्निवेशनं कृतवान्। आचार्य ममटः आदितः आरभ्य दशम उल्लासं यावत् यानि यानि काव्यतत्त्वानि सन्ति तानि सर्वाणि तत्र प्रकाशयति। तन्मध्ये व्यङ्ग्यार्थस्य अपि स्थापना तेन कृता अस्ति। व्यङ्ग्यार्थस्य स्थापना विषये सः काव्यप्रकाशस्य पंचम उल्लासं विनियोजयति। यथा कस्यचित् पदार्थस्य मध्यभागः यथा सबलः स्यात्, सः पदार्थः अपि तथा चिरस्थायी भवेत्। तद्वत् काव्यप्रकाशे यानि विषयवस्तूनि आलोचितानि सन्ति दश, तत्र काव्यप्रकाशे दश उल्लासेषु यानि काव्यतत्त्वानि आलोचितानि सन्ति तेषु पंचम उल्लासः मध्यभागः इव वर्तते। मध्यभागे पंचम उल्लासे व्यञ्जनास्थापनं ममटेन कृतमस्ति। व्यञ्जनया व्यङ्ग्यार्थस्य ज्ञानं जायते। व्यङ्ग्यार्थस्य प्राधान्ये ध्वनिरपि भवति। स च ध्वनिः काव्यस्य आत्मा अस्ति। भवन्तः जानन्ति, ममटेन साक्षात् काव्यप्रकाशे कुत्रचित् न वदति यत् रसः काव्यस्य आत्मा इति, परन्तु गवेषणया अस्माभिः एतत् निर्धारितं यत् ममटस्य अभिप्रायः एव रसः काव्यस्य आत्मा। कथमिति चेत् यद्यपि सः साक्षात् कुत्रचित् न प्रकाशयति, यथा विश्वनाथः साहित्यदर्पणे प्रकाशयति वाक्यं रसात्मकं काव्यं, ध्वन्यालोकेऽपि आनन्दवर्धनः प्रकाशयति काव्यस्य आत्मा स एवार्थः। तथा चादि कवेः पुरा क्रंच द्वन्द्ववियोगोत्थः शोकः श्लोकत्वमागतः। तवत् ममटः कुत्रचित् साक्षात् रसस्य काव्यात्मत्वेन परिकल्पनं न प्रकटयति, परन्तु सप्तम उल्लासे यदा सः दोषस्य आलोचनं करोति तदानीं सः दोषस्य लक्षणप्रसङ्गे कथयति। मुख्यार्थः तीर्दोषः, दोषस्य इदमेव लक्षणं। मुख्यार्थस्य हतिः अपकर्षः यस्मात् सः दोषः। कः मुख्यार्थः? अनुपदं सः कथयति रसश्च मुख्यः। एतेन ममटस्य अयम् अभिप्रायः गूढरूपेण वर्तते यत् रसः भवति काव्ये मुख्यः। सः रसः यदा ध्वन्यते तदानीं काव्यस्य आत्मत्वेन रसध्वनिः भवति इति आनन्दवर्धनादिभिः यदुक्तं तत् सत्यरूपेण परिणमते। अधुना तथाविधस्य व्यङ्ग्यस्य विरोधे केचन दण्डायमानाः सन्ति। ते भवन्ति व्यञ्जनविरोधिनः, मीमांसकाः, नैयायिकाः, मीमांसक एकदेशिनः, नैयायिक एकदेशिनः एवं रूपेण अनेके सन्ति। तेषां मतम् अस्मिन् काव्यप्रकाशे पंचम उल्लासे ममटः सविस्तरं खण्डयति। दृढतरेण युक्तिबलेन सः व्यञ्जनायाः स्थापनमपि करोति। इतः पूर्वम् अस्माभिः व्यञ्जनविरोधिनां केषाञ्चन मतानि अत्र आलोचितानि। तेषां मतानां खण्डनमपि ममटेन कथं कृतं तदपि अस्माभिः आलोचितम्। अधुना अवशिष्टानां केषाञ्चन व्यञ्जनविरोधिनां मीमांसकानां
मतम अत्र आकलयितुं ममटः विषयं उपस्थापयति। तेषां मतानाम् आकलनानन्तरं पुनः तेषां मतानां खण्डनमपि ममटेन विधास्यते। ममटः केन प्रकारेण तेषां विरोधिनां मतानां खण्डनम् अत्र करोति, सः विषयः पुनः अपि अस्माभिः चिन्तनीयः। अधुना पूर्वपाठानन्तरं पूर्वपाठस्य आलोचनानन्तरम् अस्माभिः अग्रे सरिष्यते। तत्र अग्रे कथं व्यञ्जनविरोधिनां मतानि सन्ति, कथं तानि मतानि ममटेन उपस्थापितानि, पुनश्च कया जुक्त्या तेषां मतानां खण्डनमपि ममटेन अत्र क्रियते, एतत् सर्वम् अस्माभिः आलोच्यते। आगच्छन्तु, सावधानतया भवन्तः शृण्वन्तु कथं ममटस्य आलोचना बलियसी वर्तते, विपक्षाणां मतं कथं दुर्बलतरं भवति। व्यञ्जनविरोधिनां मतम् उन्मूलयितुं व्यञ्जनायाः स्थापनार्थं ममटः एकम् अनवद्यं जुक्तिरूपम् अत्र उपस्थापयति। तत् जुक्तिरूपं भवति किंच रुचिं कुरु इति पदयोः वैपरीत्ये कुरु रुचिम् इति पदजुगलं यदि पठ्यते तर्हि तत्र कुरु रुचिम् इति पदात् इति वाक्यात् मनोनिवेशं कुरु इति अर्थः आगच्छति। यदि विपरीतरूपेण कुरु रुचिम् इति पदद्वयं पठ्येत तर्हि रुचिं कुरु इति वाक्यं स्यात्। अतः रुचिं कुरु इति वाक्ये यत् पदद्वयं व्यवहृतमस्ति तयोः पदयोः मध्यवर्ती वर्णद्वयं नीत्वा अन्यतपि एकं पदं जायेत, तद्भवति चिङ्कु। चिङ्कु इति पदपठनेन अश्लीलतादोषः आगच्छति। काश्मीरभाषायां लाटादिभाषायां च चिङ्कु इति पदं जोन्यर्थबोधकतया अश्लीलत्वं भवति। ममटस्य अभिप्रायः अयं यत् यदि अन्यताभिधानवादिनये रुचिमिति पदं कुरु इति पदेन सह अन्वितं सत् मनोनिवेशय इति अर्थं बोधयति, अयम् अर्थः च अभिधागम्यः भवति, तर्हि अत्र प्रतीतियोग्यः अश्लीलार्थः कथम् आगच्छेत्। अतः मनोनिवेशार्थस्य अभिधावेद्यत्वे अपि अश्लीलार्थबोधः व्यञ्जनाबोध्यः इति। अमुम् अश्लीलतार्थं काश्मीरमीमांसकाः किं नाङ्गीकुर्वन्ति वा? कुरु रुचिम् इति स्थले रुचिं कुरु इति प्रयोगं किं ते परिहरन्ति वा? अतः रुचिं कुरु प्रभृति पदेभ्यः प्रतीतियोग्यः अश्लीलतार्थः अभिधाबोध्यः न भवति, प्रत्युत व्यञ्जनाबोध्यः भवति। अत्र ममटस्य अयमेव अभिप्रायः यत् कुरु रुचिम् इति पदद्वयं वर्तते। एतत् पदद्वयम् आधारीकृत्य कस्यचित् कृते उच्यते भवान् अत्र मनः निवेशयतु। भवान् पाठे कुरु रुचिम्, भवान् पाठे मनः निवेशयतु। यदि कुरु रुचिमिति वाक्यं श्रुत्वा कश्चित् तत्र विद्यमानं पदजुगलं वैपरीत्यक्रमेण पठति तर्हि रुचिं कुरु इति वाक्यं स्यात्। ममटः अत्र पृच्छति मीमांसकानां कृते, भो मीमांसका, भवन्तः सर्वदा वाच्यार्थवादिनः भवन्ति, अर्थात् यद्यपि लक्षणवृत्तिः भवद्भिः स्वीक्रियते तथापि मुख्यार्थबाधादिना विना यत्र साधारणतया वाक्यप्रयोगः भवति तत्र सर्वत्र अभेदव्यापारः भवति। अतः अस्मिन् स्थले अभेदव्यापारेण रुचिं कुरु इति वाक्ये मनोनिवेशय इति अर्थस्य ज्ञानं भवति इति भवता स्वीक्रियते। परन्तु मूलं गत्वा किञ्चित् विचारयन्तु भवन्तः। रुचिं कुरु इति यत् पदद्वयमस्ति तत्र प्रथमपदात् चि इति वर्णः,
द्वितीय पदस्य आरंभे कु इति वर्णः अतएव रुचिं पदात् चिं कुरु इति पदात् कु इति वर्णद्वयं नीत्वा तत्र चिंकु इति अन्यत् किमपि पदं जायते। भवन्तः पश्यन्तु, रुचिं कुरु इति पदश्रवणमात्रेण मनोनिवेशय इति वाच्यार्थस्य ज्ञानं जायते, परन्तु मध्यवर्ती वर्णश्रवणमात्रेण तत्र अश्लीलार्थबोधः भवति न भवति वा? भवन्तः कथयन्तु। हे काश्मीरमीमांसकाः, भवतां भाषायां लाट भाषायां च चिंकु इति पदस्य अर्थः अश्लीलार्थः अस्ति। यदि भवन्तः एतत् न स्वीकुर्वन्ति तर्हि चिंकु रुचिं कुरु इति पदप्रयोगे भवतां सहमतिः अस्ति वा? भवन्तस्तु एतत् न कथयन्ति, कदाचित् कुरु रुचिम् इति कथयन्ति, परन्तु रुचिं कुरु इति न कथयन्ति। अत्र कथनस्य अयम् अभिप्रायः, रुचिं कुरु इति वाक्यात् मनोनिवेशय इत्येव अर्थः यदा अविधाव्यापारेण ज्ञायते तदानीं चिंकु इति श्रवणेन तत्र अश्लीलतार्थबोधः व्यञ्जनव्यापारेण एव भवति, न तु अविधाव्यापारेण। अतः भवद्भिः अकामैः अपि व्यञ्जनव्यापारः स्वीकर्तव्यः। यदि व्यञ्जनव्यापारः न स्वीकरिष्यते तर्हि चिंकु इति पदात् अश्लीलतार्थबोधः न स्यात्। परन्तु भवन्तः स्ववक्षसा हस्तं दत्त्वा एतत् किं वक्तुं समर्थाः भवेयुः यत् चिंकु इति पदात् अश्लीलतार्थबोधः न भवति इति। यदि अश्लीलतार्थबोधः भवति तर्हि असौ अर्थबोधः कदाचित् अविधाव्यापारेण न भवति, असौ अर्थबोधः व्यञ्जनव्यापारेण भवति इति सर्वथा भवद्भिरपि व्यञ्जनव्यापारः स्वीकर्तव्यः। प्रकारान्तरेण पुनः व्यञ्जनविरोधिनां मतं खण्डयितुं ममटः कथयति, भवद्भिः अवश्यं व्यञ्जनव्यापारः स्वीकर्तव्यः। नो चेत् दोषाणां जे नित्यदोषाः अनित्यदोषाः इति विभागाः परिकल्पिताः सन्ति तेषां दोषाणां विभागपरिकल्पनं निरर्थकं स्यात्। श्रुतिदुष्टादयः केचन दोषाः सन्ति, ते अनित्याः दोषाः भवन्ति। चित्तसंस्कृतिप्रभृतयः रसदोषाश्च जे केचन सन्ति ते तु नित्यदोषाः भवन्ति। ममटस्य अत्र अयम् अभिप्रायः, नित्यदोषाः इति कथनेन येषां दोषाणां कदाचित् निवारणं कर्तुं न शक्यते अथवा जे दोषाः सर्वदा एव दोषरूपेण गण्यन्ते, काव्यस्य मूल्यवृद्धिः कदाचित् तैः दोषैः न जायते, ते भवन्ति नित्यदोषाः। एवं अनित्यदोषाः अपि केचन सन्ति, जे दोषाः सामयिकरूपेण दोषत्वेन परिगण्यन्ते, परन्तु सामग्रिकदृष्ट्या सामग्रिकतया ते नित्यदोषाः न भवन्ति, अनित्यदोषाः भवन्ति। कथमिति चेत् एकस्मिन् स्थाने यदा ते दोषरूपेण परिगण्यन्ते तदा स्थानान्तरे ते दोषाः गुणपदवाच्याः भवन्ति, अतः तेषाम् अनित्यत्वम् इति संज्ञा जायते। भवन्तः पश्यन्तु छात्राः मम प्रियाः श्रद्धेयाः, श्रुतिदुष्टादयः केचन दोषाः सन्ति। तत्र श्रुतिकटुप्रभृतयः शब्दाः यदि व्यवहृताः भवन्ति शृङ्गारे करुणे शान्ते तर्हि तत्र ते दोषाः भवन्ति। तत्र उक्तमस्ति करुणरसे शृङ्गाररसे शान्तरसे च कोमलवर्णानां प्रयोगः भवेत्, माधुर्यगुणस्य स्थितिः तत्र भवेत्, असमाससङ्घटनापि तत्र भवेत्। अतः यदि श्रुतिकटु दोषाणां तत्र प्रयोगः स्यात्, श्रुतिकटु इत्युक्ते तत्र खफ छठ थ घ झ ढ ध भ इत्यादि वर्णानां प्रयोगः यदि भवेत् शृङ्गाररसे तर्हि तत्र कर्णकटुता जायते। शृङ्गाररसे न केवलं शान्तरसे करुणरसे च
यदि एतादृशानां वर्णानां व्यवहारः स्यात्, दीर्घसमासयुक्तानां पदानां व्यवहारः स्यात्, अपि च महाप्राणघटितानां वर्णानां व्यवहारः स्यात्, तर्हि तत्र श्रुतिकटुदोषः आपतति। श्रुतिकटुदोषः शृङ्गारे करुणे शान्ते च दोषतां गच्छति। परन्तु यदा एते दोषयुक्ताः काव्यविशेषाः, वाक्यविशेषाः, पदविशेषाः रौद्रे विवक्षे च एते दोषाः प्रयुज्यन्ते, श्रुतिकाटवः शब्दाः प्रयुज्यन्ते, तदानीं ते शब्दाः तत्र गुणः भवन्ति। भवन्तः जानन्ति ओजो गुणः तत्र एभिः शब्दैः व्यज्यते, न तु कोमलशब्दैः ओजगुणस्य व्यञ्जनत्वं जायते। दीर्घसमासयुक्तेन पदेन दीर्घसमासयुक्ताः शब्दाः ये सन्ति, महाप्राणघटिताः ये वर्णाः सन्ति, एवं च संयुक्त वर्णाः ये सन्ति। संयुक्त वर्ण इत्युक्ते तत्र मूर्ध्नि वर्ग्यन्तगा वर्णाः इति संयुक्ताः न भवन्ति वर्णाः, एते तु माधुर्यस्य व्यञ्जकाः। एतद् भिन्ना अन्ये ये संयुक्ताः वर्णाः सन्ति, दीर्घसमासयुक्ताः सन्ति, तत्र तेषां प्रयोगे श्रुतिकटुता दोषः जायते। अत्र इदमेव तात्पर्यं, यदा श्रुतिकटुदोषः कुत्रचित् दोषः भवति, कुत्रचित् गुणः भवति। अतएव अत्र नित्यदोषः अनित्यदोषः एवं रूपेण भागः क्रियते। अत्र तु अयं दोषः अनित्यदोषः न नित्यदोषः, परन्तु नित्यदोषे चित्तसंस्कारदोषः, चित्तसंस्कृतिदोषः आगच्छति, रसदोषाः अपि आगच्छन्ति। ते सर्वदा एव नित्यदोषाः भवन्ति। व्याकरण त्रुटिः यत्र भवति तत्र चित्तसंस्कृतिदोषः आगच्छति। चित्तसंस्कृतिदोषः कदाचित् गुणपदवाच्यः न भवति, अतः असौ दोषः नित्यदोषः। एवं अपि रसदोषः, रसदोषः अपि नित्यदोषः। यदि भवद्भिः केवलम् अभिधाव्यापारः स्वीक्रियते, ममटस्ययं प्रश्नः मीमांसकानां कृते, व्यञ्जनविरोधिनां कृते, अभिधावादिनां कृते, ये तावत् केवलम् अभिधां स्वीकुर्वन्ति तेषां कृते ममटस्य अयमेव प्रश्नः। यदि भवन्तः व्यञ्जनव्यापारं न स्वीकुर्वन्ति तर्हि दोषाणां नित्यविभागः कदाचित् कल्पयितुं न शक्यते। कथमिति चेत् अभिधाव्यापारेण नित्यदोषाः भवन्तु नाम अनित्यदोषाः भवन्तु नाम सर्वत्र एव ते समानाः भविष्यन्ति। अभिधाव्यापारस्य अयम् एव महिमा अस्ति। परन्तु व्यञ्जनव्यापारः किं करोति? यथा मलपदार्थं किञ्चित् परिष्कारकं परिष्करोति, तद्वत् व्यञ्जनव्यापारः यदपेक्षते व्यङ्ग्यार्थस्य प्रकाशनार्थं तदेव गृह्णाति। यत्र अभिधेयार्थस्य प्रकाशनार्थं यत् अपेक्षते तत्तु त्यज्यते। अतः व्यञ्जनव्यापारस्य स्वीकारः अस्माभिः करणीयः, भवद्भिरपि करणीयः। अभिधाव्यापारबोध्यः अर्थः सर्वत्र अनुकूलः न भवति। एतदपि ममटः सोदाहरणं प्रतिपादयति। सः अभिधावादिनां कृते पृच्छति, यदि अभिधाव्यापारेण सर्वत्र अर्थबोधः क्रियेत तर्हि भवन्तः पश्यन्तु अत्र कथम् अर्थबोधे वैषम्यं जायते। एतदर्थं सः कुमारसम्भवस्य पञ्चमसर्गात् एकं पद्यम् उदाहरति। पद्यं यथा द्वयं गतं सम्प्रति शोचनीयताः समागम प्रार्थनया कपालिनः कला च सा कान्तिमती कलावत त्वमस्य लोकस्य च नेत्रकौमुदी। कपट ब्रह्मचारी पार्वतीं निकषा गच्छति। तत्र पार्वत्याः निकटे दण्डायमानः कपटवेषधारी शिवः शिवस्य निन्दं करोति। कथयति, हे पार्वती, अधुना द्वयं गतं सम्प्रति शोचनीयताम्। द्वयम् अर्थात वस्तुद्वयम् अधुना शोचनीय अवस्थां गतं। कथं?
कपालिनः समागम प्रार्थनया कपालिना सह मम मिलनं भवतु इति विचार्य वस्तुद्वयस्य शोचनीय अवस्था जाता। किं किं तद वस्तुद्वयम्? एकं भवति चन्द्रस्य कान्तिमती कला, अपरं भवति अस्य लोकस्य भुवनस्य नेत्र कौमुदी स्वरूपा भवति। अर्थात चंद्रकला अपि शिवेन सह मिलितुम् इच्छन्ति, शोचनीयां अवस्थां गता। भवती अपि शिवेन सह मिलितुम् इच्छन्ति, शोचनीय अवस्थां गमिष्यति। कथमिति चेत् सः कपाली कपालधारणकारी अस्ति। जः कपालं धारयति सः अतीव निर्धनः, तस्य निकटे धनं किंचिदपि नास्ति। बुभुक्षितः सः सर्वदा भ्रमति, तस्य शरीरस्य शोभापि नश्यति। तर्हि लोकस्य नेत्रकौमुदी स्वरूपात्वं तत्र शिवम् आश्रित्य तत्र शिवस्य निकटं गत्वा कथं शोभां प्राप्तुं समर्था भविष्यसि। अतः त्वमपि निष्फलत्वं गता। अपरं च चंद्रकलापि शिवस्य शिरसि वर्तते। अतीव कोमलांगी सुंदरी सा चंद्रकला, सापि जटाजुट मध्ये लग्ना सती स्वस्य शोभां त्यजति। अतएव सापि निष्फलत्वं गता। अयं भवति जुगुप्सितार्थः। अत्र कवेः अयम् अभिप्रायः पार्वत्याः कृते जुगुप्सम् उत्पादयितुं कपालिनः इति पदस्य प्रयोगः अत्र समीचीनः। यदि भवन्तः कथयन्ति वाच्यार्थः सर्वदा एव समानः, सर्वेषाम् अर्थानां कृते वाच्यार्थस्य एव आवश्यकता वर्तते, तर्हि अत्र पिनाकिनः इति पदस्य प्रयोगः कविना कथं न कृतः? भवन्तः पश्यन्तु, पिनाकिनः इति पदस्य प्रयोगे शिवस्य या अवस्था सूच्यते, कपालिनः इति पदस्य प्रयोगे शिवस्य सा अवस्था न सूच्यते। कपालिनः इति पदस्य प्रयोगे शिवस्य दुरवस्था सूच्यते, पिनाकिनः इति पदस्य प्रयोगे शिवस्य बलवत्वं सूच्यते। तर्हि यदि एकस्य पदस्य परिवर्तनेन अवस्थाद्वयस्य अपि परिवर्तनं भवति, तर्हि कथम् एकः एव विधव्यापारः सर्वत्र समानः भवेत्? तर्हि कपाली इति शिवः अर्थः, पिनाकी इति अपि शिवः अर्थः। तर्हि अविधव्यापारेण उभयोः अर्थः समानः भवतु। एतद् भवन्तः अङ्गीकुर्वन्ति वा? कदाचित् अविधव्यापारेण सर्वेषां अर्थानां समागमः भवतु इति ये वदन्ति, ते तु कदाचित् एतत् न स्वीकरिष्यन्ति। यत् अविधव्यापारेण कपालिनः इति पदस्य यः अर्थः पिनाकिनः इति पदस्य स एव अर्थः भवतु इति। अतः भवद्भिरपि व्यञ्जनव्यापारः अवश्यं स्वीकर्तव्यः इति। तर्हि पिनाकिनः इति पदप्रयोगेण यः जुगुप्सार्थः आगच्छति, सः जुगुप्सार्थः पार्वती कृते ज्ञात्वा एव कविना प्रयुक्तः, शिवेन प्रयुक्तः। अतएव अयम् अर्थः एव व्यञ्जनबुद्ध्यः, न तु अविधा बोध्यः। यः वाच्यार्थः सः व्यङ्ग्यार्थः इति वक्तुं न शक्यते। वाच्यव्यङ्ग्ययोः मध्ये पुनः महद् अन्तरं वर्तते। यतो हि वाच्यार्थः सर्वेषां प्रतिपत्तॄणां कृते एकः, परन्तु व्यङ्ग्यार्थः भिन्नः अस्ति। एतत् प्रतिपादयितुम् आचार्यः मम्मटः एकं बहुल प्रयोगयोग्यं वाक्यम् उदाहरति। तद् वाक्यं भवति गतोऽस्तमर्कः। अत्र भवन्तः पश्यन्तु, अर्कः अस्तं गतः। अर्को नाम सूर्यः। अस्तं गतः इत्युक्ते अस्ताचलं गतः, सायंकालः आगतः। संध्याकाले सूर्यः अस्ताचलगामी भवति इति एकं वाक्यम् अत्र प्रयुक्तमस्ति। अस्य वाक्यस्य अविधेय अर्थः एकः, तत्र कदाचित् भिन्नः न भवति। परन्तु अस्य वाक्यस्य श्रवणानन्तरम् अन्ये ये अर्थाः आगच्छन्ति ते तु प्रतीयमानार्थाः भवन्ति। ते प्रतीयमानार्थाः सर्वदा भिन्नः भिन्नः अपि भवन्ति।
तत्र बोद्धृ विषयं नीत्वा तत्र वक्ता तु एकवारं गतोस्तमर्कः इति उच्चारयति। तत्र वक्तृभेदेन बोद्धृभेदेन तस्मात् वाक्यात् कथं व्यङ्ग्यार्थस्य विविधता जायते तत् अधुना ममटः आलोचयति। भवन्तः पश्यन्तु, यदि इदं वाक्यं कश्चित् पूजकः वदति गतोस्तमर्कः, तर्हि अस्मात् वाक्यात् अस्माभिः किं ज्ञायते? पूजकस्य अभिप्रायः देवमन्दिरे सन्ध्यावन्दनादिकम् अधुना कर्तव्यम् इत्येव व्यङ्ग्यार्थः भवति। यदि इदं वाक्यं माता पुत्राणां कृते कथयति, बालकानां कृते कथयति वा स्वस्य बालकस्य कृते कथयति, तर्हि बहिः अधुना खेलनं न करणीयं, क्रीडनीयकमानीय गृहम् आगच्छ, अधुना अध्ययनस्य अवसरः समागतः। यदि इदं वाक्यं कश्चित् गोपालः कथयति, तर्हि अपरस्य गोपालस्य कृते अस्मात् वाक्यात् अर्थान्तरबोधो जायते। यथा पूजकेन उक्तं तत्र यः अर्थः, यथा मात्रा उक्तं तत्र यः अर्थः, ततोपि भिन्नः अर्थः अस्मिन् वाक्येऽपि आगमिष्यति। गोपालः कथयति गतोस्तमर्कः, अस्मद्वाक्यात् गावः सङ्घ्रियन्ताम् अधिकं दूरं प्रति गावः अस्माभिः न नेतव्याः इति एवं रूपेण अर्थान्तरस्य प्रतीतिर्भवति। पुनः यदि इदं वाक्यं काचित् विरहिणी कथयति गतोस्तमर्कः, तर्हि अधुना चन्द्रः उदेष्यति, चन्द्रस्य किरणं दृष्ट्वा चन्द्रस्य किरणम् अनुभूय मम विरह अवस्था वर्धिष्यते, इतोपि अहम् अधिकं विरहं सोढुं न शक्नोमि इति अपि व्यङ्ग्यार्थः आगच्छति। कथनस्य अयम् अभिप्रायः तत्र वक्तृभेदेन गतोस्तमर्कः इति वाक्यस्य अर्थान्तरप्रतीतिर्भवति, गतोस्तमर्कः इति अर्थान्तरप्रतीतिर्भवति, परन्तु वाच्यार्थः एक एव। सूर्यः अस्तं गतः इति अविधेयार्थः एकः, परन्तु वक्तृदृष्ट्या अत्र अर्थान्तरस्य प्रतीतिः भिन्ना भवति। यदि यः वाच्यार्थः सः व्यङ्ग्यार्थः इति उच्येत, तर्हि गतोस्तमर्कः इति वाक्यं विभिन्नैः जनैः उक्तं यदस्ति ततः वाक्यात् अर्थान्तर प्रतीतिः न भवेत्, एकस्यैव अर्थस्य प्रतीतिः भवेत्। परन्तु भवन्तः वदन्तु, किं तत्र एकस्यैव अर्थस्य बोधो जायते अथवा अर्थान्तरस्य बोधो जायते? यदि अर्थान्तरस्य बोधो जायते तर्हि सः अर्थान्तरबोधः कदाचित् अभिधया न भवति, प्रत्युत तदर्थं व्यापारान्तरस्य अपि स्वीकारः अपेक्षते। स च व्यापारः व्यञ्जनव्यापारः इति। अत्र आचार्यः ममटः स्वाभिप्रायं वक्तुम् एतत् यत् उक्तवान् ततः अस्माभिः एतत् ज्ञायते यत् अविधाव्यापारः एकः इति स्वीक्रियते, परन्तु गतोस्तमर्कः इति वाक्यात् सूर्यास्तरूपः एकः अर्थः बोध्यः भवति अभिधया, परन्तु अर्थान्तरबोधः अत्र यः भवति सः अर्थान्तरबोधः कदाचित् अभिधया न भवति, अपि च व्यञ्जनया भवति इति अवश्यं स्वीकरणीयम् अस्माभिः। पुनः वाच्यव्यङ्ग्ययोः मध्ये भेदं प्रकाशयितुं ममटः लिखति, वाच्यव्यङ्ग्ययोः निशेषच्युत इत्यादौ निषेध विद्यात्मना निशेषच्युत चन्दनम् इत्यादि पद्ये वाच्यार्थः
वापिं स्नातुं गता न पुनः तस्य अधमस्य अन्तिकं गता इति। परन्तु व्यङ्ग्यार्थः भवति त्वं वापिं स्नातुं न गता प्रत्युत रन्तुं गता। अत्र इदं तात्पर्यं वाच्यार्थः निषेधरूपः यदा भवति व्यङ्ग्यार्थः विधिरूपः इति अत्र अस्ति। पुनः स्वरूपविलक्षणतां दर्शयितुं ममटः लिखति कथमवनिपदर्पो जन्निशता सिधारा दलन गलितमूर्ध्ना विद्विषांसीकृता श्रीः ननु तव निहतारेरप्यसौ किं ननीता त्रिदिवमुपगताङ्गै वल्लभा कीर्तिरेभिः। अत्र चाटुकारः कथयति राजन् भवता शत्रूणां शिरांसि कर्तितानि ते शत्रवः स्वर्गं गताः परन्तु भवतः कीर्तिरूपा पत्नी अपि शत्रुभिः स्वर्गं नीता। एतेन वाच्यार्थः निन्दारूपः अस्ति परन्तु प्रतीयमानार्थः स्तुतिरूपः अस्ति। प्रतीयमानार्थः स्तुतिरूपः इति कथनेन भवतः कीर्तिः अपि स्वर्गे भ्रमति। अतः वाच्यव्यङ्ग्ययोः मध्ये विलक्षणता अत्रापि वर्तते। अतः वाच्यव्यङ्ग्ययोः मध्ये भेदः स्वीकरणीयः। बोद्धृमात्र विदग्ध व्यपदेशयोः इति रूपेण अपि वाच्यव्यङ्ग्ययोः भेदः वर्तते। तत् प्रतिपादयितुं ममटः कथयति शब्दज्ञान सामान्यवान् इति अर्थः ज्ञाता अथवा बोधा। वाच्यार्थः सर्वदा साधारणत्वात् सामान्यज्ञानवतः जनस्य पक्षेपि सुबोधः स्यात् परन्तु प्रतीयमानार्थः विदग्धजनव्यपदेश्यः भवति। तथाविध वैदग्ध्यं विना व्यङ्ग्यार्थबोधः न स्यात्। अतः उभयोः मध्ये कार्यगतः भेदः अस्ति। वाच्यार्थबोधने बोद्धृव्यपदेशः व्यङ्ग्यार्थबोधने विदग्धव्यपदेशः इति कार्यभेदः। संख्याभेदविषये गतोस्तमर्कः इत्यस्माभिः पूर्वं प्रदर्शितं। तत्र यदा वाच्यार्थः एकः भवति तदानीं प्रतीयमानार्थः अनेकः भवति। अतएव उभयोः मध्ये संख्याभेदः वर्तते। विषयभेदः अपि वर्तते। तत्र प्रियायाः सभ्रण अधरं दृष्ट्वा कस्य वा रोषः न जायते सभ्रमर पद्ममाघ्रायिणी वारितवामे सहस्व इदानीं कस्य वा न भवति रोषः दृष्ट्वा प्रियायाः सभ्रणमधरं सभ्रमर पद्माघ्रायिणी वारितवामे सहस्व इदानीम्। अत्रापि वाच्यव्यङ्ग्ययोः मध्ये भेदः वर्तते। तत्र नायकम् उद्दिश्य सखी वदति हे नायक तव प्रियायाः अधरः न परपुरुषेण दष्टः अपि च भ्रमरयुक्त पद्मस्य आघ्राणकरणेन सः भ्रमरः तव प्रियायाः अधरं दष्टवान्। अतएव तव प्रियायाः अधरे या क्षतिर्वर्तते सा क्षतिः न उपनायक दंशनेन चुम्बनेन वा अपि च भ्रमर दंशनेन भवति। अत्र वाच्यार्थः नायिका विषयः अस्ति। यतो हि नायिकां सम्बोध्य तस्याः सखी एतत् वदति अस्मात् वाच्यात् जायमानः व्यङ्ग्यः नायिकायाः कान्तगतः सपत्नीगतः श्वश्रुगतः एवं रूपेण तत्र विषयभेदः अपि अस्ति। इयं नायिका भ्रमरेण दष्टाधरा न तु बीटेन इति व्यङ्ग्यस्य वाच्यं विहाय भिन्नविषयत्वात् वाच्यव्यङ्ग्ययोः मध्ये विषयभेदः ममटेन प्रदर्शितः। अन्ततो गत्वा ममटः कठोरवचसा प्रतिपादयति यत् वाच्यव्यङ्ग्ययोः मध्ये इत्थं भेदेषु प्रदर्शितेषु अपि यदि उभयोः मध्ये भेदः नास्ति इति उच्यते उभौ एकरूपौ इति उच्यते तर्हि नीलपितादिषु अपि भेदः कथं स्वीक्रियेत। वृद्धपरम्परामनुसृत्य ममटः अपि कथयति यत् अयङपभेदः भेदहेतुर्वा यत् विरुद्धधर्माध्यासः कारणभेदश्च। अत्र इदं तात्पर्यं यत् भेदस्य अयङपभेदः अथवा भेदस्य कारणमिति उच्यते यत्र उभयोः वस्तुनोः विरुद्धधर्माध्यासः भवति अथवा उभयोः यत् कारणं तयोः कारणयोः मध्ये भेदः स्यात्। यथा घटः एकं वस्तु पटश्च अन्यत वस्तु एकं वस्तु जलानयनकर्मणि यदा प्रयुज्यते तदा अन्यद वस्तु शरीराच्छादनकर्मणि प्रयुज्यते।
उभयोः धर्मः समानः नास्ति, अतः उभयोः मध्ये भेदः अस्ति। उभयोः यत् कारणम् अर्थात् घटस्य दण्डचक्रमृत्तिकाः कारणम् एवं पटस्य तन्तुप्रभृतयः कारणम्। उभयोः घटपटयोः यत् कारणानि सन्ति तेषां मध्येपि भेदः अस्ति, अतः उभयोः मध्ये भेदः स्वीकर्तव्यः। तद्वत् वाच्यव्यङ्ग्योः मध्ये अपि भेदः स्वीकर्तव्यः। अधुना एतावत् पर्यन्तं काव्यप्रकाशस्य पञ्चमोल्लासे व्यञ्जनायाः स्थापननिमित्तं महान्तं परिश्रमं कृतवता ममटेन विरोधिनां मतानि खण्डितानि। तत्र विरोधिनां यत् मतमासीत् तन्मतं समूलम् उत्पाटितं। विभिन्नयुक्तिबलेन ममटः व्यञ्जनायाः स्थापनं कृतवान्। अतएव इतः परं जे व्यञ्जनविरोधिनः अवशिष्यन्ते अथवा भाविनिकाले अपि कदाचित् व्यङ्ग्यार्थस्य वैपरीत्यं जे केचित् वदिष्यन्ति ते अत्र काव्यप्रकाशस्य पठनं कृत्वा नीरवाः भवेयुः। कदाचित् तेषां स्वरः व्यञ्जनविरोधी न भवेत्। प्रियशिष्याः प्रियछात्राः, अधुना एतावत् पर्यन्तम् अस्माभिः व्यञ्जनायाः स्थापनप्रसङ्गे किञ्चित् आलोचितं। भवन्तः गृहं गत्वा मूलपाठम् अवलोक्य सावधानतया अस्माभिः यत्र यत् आलोचितं तदपि परिशील्य व्यञ्जनस्थापने कृतमतयः भवन्तु इति भवतां कृते शुभेच्छां प्रदाय विरम्यते मया अत्र। स्वागतं भवतां कृते। भवतां योगदानाय अपि मया शुभेच्छा अत्र प्रदीयते। अधिकेन अलम् अत्रैव अहं विरतोऽस्मि। धन्यवादः।